सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। जयसलमेरस्य राजा रतनसिंहः, तस्य पुत्री रत्नावली शौर्येण अप्रतिमा। कदाचित् अल्लावुदीनस्य सेनापतिः मल्लिकाफरः रतनसिंहं पराजेतुं ससैन्यम् आगतः। युद्धम् आरब्धम्। राजकुमारी रत्नावली जयसलमेरस्य सैन्यस्य नेतृत्वम् ऊढवती। युद्धारम्भानन्तरं द्वित्रदिनाभ्यन्तरे एव मल्लिकाफरः शत्रुहस्तं गतः अभविष्यत्। किन्तु दैवयोगात् सः कथञ्चित् आत्मानं रक्षन् रणरङ्गात् पलायनम् अकरोत्। अतः सः ज्ञातवान् यत् शौर्येण एतत् सैन्यं जेतुं न शक्यम् इति। तस्मात् सः कुतन्त्रम् आश्रितवान्। कस्मैचित् निर्धनाय वृद्धाय रजपूताय सुवर्णमुद्राग्रन्थिं दत्त्वा सः अवदत्, दुर्गस्य अन्तः गमनाय मार्गं दर्शय इति। वृद्धः प्रतिवचनं न अवदत्। अतः मल्लिकाफरः पुनः अवदत्, यदि भवान् दुर्गस्य अन्तः गमनाय मार्गं दर्शयेत् तर्हि पुनरपि प्रभूतं धनं दास्यामि इति। अस्तु, चिन्तयिष्यामि इति अवदत् सः वृद्धः। ततः द्वित्राणां दिनानाम् अनन्तरं सः वृद्धः मल्लिकाफरस्य प्रस्तावम् अङ्गीकृत्य मल्लिकाफरीयान् कांश्चन सैनिकान् दुर्गस्य दुर्बलस्थानं प्रति नीतवान्। मल्लिकाफरः, अस्मान् शस्त्रसङ्ग्रहालयं प्रति एव नय इति उक्त्वा पुनरपि 500 सुवर्णनाणकानि अयच्छत्। सः वृद्धः सर्वान् सैनिकान् दुर्गस्य अन्तः नीत्वा एकं मार्गं प्रदर्श्य, एतेन एव मार्गेण अग्रे गच्छन्तु भवन्तः, अभीष्टं सिद्धं भविष्यति इति अवदत्। सर्वे मल्लिकाफरसैनिकाः महता उत्साहेन अग्रे गतवन्तः। क्षणाभ्यन्तरे तेषाम् उत्साहः समूलं विनष्टः। यतः ते सर्वे सैनिकाः तृणपर्णादिभिः आच्छन्ने गर्ते पतिताः आसन्। गर्ते पतनात् केषाञ्चित् हस्तपादादयः भग्नाः, अन्ये केचन विशेषतः व्रणिताः अभवन्। गर्तात् उपरि आगन्तुं केनापि न शक्तम्। सः वृद्धः अवञ्चयत इति अजानन्ते। तावता गर्तस्य ऊर्ध्वभागात् रत्नावल्याः ध्वनिः श्रुतः। अयि दुर्मार्गगामिनः, कुतन्त्रेण अस्मद्दुर्गं प्रवेष्टुं प्रयत्नं कृतवद्भिः भवद्भिः योग्यमेव दण्डनं प्राप्तमस्ति। रजपूतकुले जाताः कदाचिदपि विश्वासद्रोहं कर्तुं न अर्हन्ति। भवद्भिः धनग्रन्थिं दत्तः यत् तत् सः आर्यः वृद्धः माम् अवदत्। अतः मया एव सः सूचितः, तेन किं करणीयम् इति। तस्य परिणामः एव भवद्भिः एषा दुर्गतिः प्राप्ता इति।